तत्र तस्य इदानीं उपरि नुदतु, गोटु इत्यादिकं लिखितमस्ति खलु, हा एच्टिटिपि इत्यादिकम् अस्ति, तत् तस्य उपरि नुदतु, तस्य उपरि हा नुदतु इत्युक्ते क्लिक् करोतु। उद्घाटितं वा? अत्र पूर्वं नागतं भवत्या, प्रथमवारम् आगच्छति, अत अत्र पूर्वं नागतं भवत्या, इदानीमेव प्रथमवारम् आगच्छति खलु? आ आ आम महोदय, आम महोदय, आम एव त्वम् अन्य तत्र भवती अन्यत्र गत्वा एडिट् कर्तुं न शक्यते इति वदन्ती आसीत्। इदानीं हा हा तत्र हा टेलिग्राम् मध्ये एकः सङ्केतः, पुनः टेलिग्राम् मध्ये गच्छतु। टेलिग्राम एकम टेलिग्राम् मध्ये गच्छतु, भवती टेलिग्राम् मध्ये गच्छतु इत्युक्ते न गच्छन्ती अस्ति। टेलिग्राम्, टेलिग्राम् इत्युक्ते टेलिग्राम अधः हा सूचीम् इतोपि अधः आकर्षतु, तत्र तदेव टेलिग्राम्, तत् ज़ूम्, तद् न टेलिग्राम्, तदेव। इदानीं तत्र पठतु, पठतु तत्र किं लिखितमस्ति। इण्टर्नेट् आर्चीव् गोपालदेशिकान्निकम् उपरि उपरि HTTPS आर्चीव् डाट् आर् ओ आर् जि उपरि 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 ततः आर्या हिन्दूयिसम् ब्राञ्चेस् वैष्णवा श्रीसम्प्रदाय क्रिया आह्निकशेषा रामभद्राचार्यकृतम् इति सञ्चिकां प्राप्नोतु इदानीं क्रोम् मध्ये पुनः गच्छतु। क्रोम् मध्ये क्रोम् तद् टेलिग्राम् अस्ति, दक्षिणपार्श्वे, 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 पूर्वमेव उद्घाटनमस्ति, तत्र इतोपि दक्षिणपार्श्वे, तद् ज़ूम् अस्ति, तत्र नुदतु, क्लिक् करोतु। इदानीं तत्र सञ्चिकां प्राप्नोतु, आर्याः, आर्यः इति दक्षिण वामपार्श्वे, वामपार्श्वे तत्र इद आ आ उद्घाटनं, डबल् नु क्लिक्, आ आ डबल् क्लिक्, एंटर। हिंदुइज्म, लुई ब्रांचेस, वैष्णव, अधः गच्छतु, अधः गच्छतु, अधः गच्छतु इत्युक्ते स्क्रॉल् करोतु, तथा एक मिनिट् एक मिनिट् अधः गच्छतु, अधः गच्छतु, इतोपि अधः, एक मिनिट् श्रीसम्प्रदायः इत्यत्र गच्छतु, इदानीं क्रिया इत्यत्र गच्छतु, अधः गच्छतु, अधः गच्छतु, अधः गच्छतु, क्लिक् करोतु इति न उक्तम्, अधः गच्छतु इति उक्तम्, अधः गच्छतु। एकं मिनिट् आह्निकशेषः इति दृश्यते वा? तत्र क्लिक्, डबल् क्लिक् करोतु, प्रतीक्षितम्। इदानीम् अत्र एडिट् कर्तुं भवती शक्नोति, एडिट् कर्तुं प्रयतताम्, एण्टर् करोतु, एण्टर् स्थापयतु। इदानीं किञ्चित् परिवर्तनम् अस्तु वा, एव पाठः परिवर्तनीयः भवत्या। इदानीं स्पष्टं खलु, तत्र आर्कैव् डाटा दृष्ट्वा एतत् समीकरणीयं भवत्या। इदानीं कथं करणीयमिति पश्चात् वदामि, परन्तु तस्मात् पूर्वं कार्यं कथं रक्षणीयम् इति पश्यामः। इदानीम् एकं न्यू लैन् अस्ति, लैन् नम्बर् 16 इति, हलो, इदानीं सेव् करोतु, सेव सेव् कथं करोति, कण्ट्रोल् एस् इति कर्तुं पश्यामः, कंट्रोल एस्, एस कृतवती वा, कंट्रोल एस कृतवती वा, कृतवती कृतवती अस्तु, पश्यामः। इदानीं तत्र वामपार्श्वे पश्यतु, वामपार्श्वे सूचीं सम्पूर्णतया वामपार्श्वे,
सम्पूर्णतया वामपार्श्वे उपरि नयतु, उपरि उपरि एव तस्मिन्नेव स्तम्भे उपरि नयतु, यत्र वन् इति दृश्यते तत्र नयतु। आन्निकम् न न न, वन् इति दृश्यते उपरि तस्मिन्नेव स्तम्भे उपरि उपरि नयतु, वन् इति दृश्यते कुत्र दृश्यते पश्यतु। उपरि हा वन् इति कुत्र दृश्यते, वन् एकम्, एकम् इति संख्या कुत्र दृश्यते। न न, भवती नावगतवती, सूचीं तत्र वामपार्श्वे सम्पूर्णतया वामपार्श्वे नयतु अहं वदामि। ततः ततः अधः वाम इतोपि वामपार्श्वे सूचीम्, इतोपि वामपार्श्वे। इतोपि इदानीं किञ्चित् अत्र नयतु अग्रिमं। कंट्रोल शिफ्ट न न न न, किमपि न करोतु, इतोपि अधः गच्छतु, सूचीम् अधः नयतु, किञ्चित् अधः नयतु, इतोपि किञ्चित् अधः नयतु, इदानीं सर्च् अस्ति, इतोपि अधः नयतु, तत्र तत्र अस्ति वा, तत्र गन्तुम् उक्तम्। इदानीं एतत् परिवर्तनं यत् कृतवती तद् रक्षणीयं कथम् इति वदन् अस्मि, तत्र तस्य उपरि नुदन्तु। समीचीनम्, अत्र किमपि सन्देशं लिखतु, करेक्षन् अथवा एडेड् अ न्यू लैन् इति किमपि लिखतु, पङ्क्तिर्योजिता। समीचीनं समीचीनम्। इदानीं तत्र उपरि टिक् मार्क् अस्ति, तस्य उपरि नुदतु। समीचीनं, तर्हि इतः परम् एतत् 16 लैन् नम्बर् 16 यत् तत्र हरिद्वर्णः आसीत्, इदानीं हरिद्वर्णः गतः, दृष्टं वा। तस्य अर्थः भवत्याः कार्यं सुरक्षितम् अस्ति, अन्तर्जाले सुरक्षितम् अस्ति, भवत्याः सङ्गणकं नष्टम्, भवत्याः कृतं कार्यं रक्षितमस्ति इति अर्थः। एतावत् किं भवती किमपि कार्यं कृतवती, एतद् परिवर्तनं कृतवती अत्र, तद् .com इत्यत्र गत्वा रक्षितं भवति, तद् गत्वा इदानीं मह्यं कथं प्रेषणीयम् इति, एतावत् भवती कथं परिवर्तनीयम् इति दृष्टवती, कथं रक्षणीयम् इति दृष्टवती, इदानीं विश्वासं प्रति कथं प्रेषणीयम् इति ज्ञास्यति, तत् कथम् इति वदामि वा, टेलिग्राम् द्वारा सन्देशं प्रेषयामि। सन्देशः प्रेषितो वा, इदानीं नूतनसन्देशः पठतु। न, किमपि टैप् न करोतु, मया सन्देशः प्रेषितः, पश्यतु मया सन्देशः प्रेषितः, मया सन्देशः नूतनः प्रेषितः 2:23 PM इति समये, तत्र आम् पठतु महोदय. किं प्रेषितम् इति पठतु। Then go to https://github.com/usha2911 and send a pull request. तर्हि तत्र गच्छतु आदौ, इदानीम् एतत् परिवर्तनं विश्वासाय कथं प्रेषणीयम् इति द्रक्ष्यति, तत् तस्य उपरि क्लिक् करोतु। समीचीनम्, इदानीम् अत्र आदौ एकवारं सिङ्क् फोर्क् इति करोतु, अहं पूर्वम् उक्तवान् भवती न कृतवती, तस्य अधः सूची यत्र अस्ति तस्य अधः सिङ्क् फोर्क् इति अस्ति, अधः अधः सूचीम् अधः आनयतु, सिङ्क् फोर्क् फोर्क् इत्यस्य उपरि नुदतु, अप्डेट् ब्राञ्च् इति करोतु, अप्डेट् ब्राञ्च्। समीचीनम्, एतत् काले काले करणीयं, भवतु इदानीं काण्ट्रिब्यूट् इति नुदतु, काण्ट्रिब्यूट् उपरि सिङ्क् फोर्क् पार्श्वे, सिङ्क् फोर्क् नुदितवती तस्य वामपार्श्वे काण्ट्रिब्यूट्, ओपन् पुल् रिक्वेस्ट् इति करोतु। समीचीनम्, अधः गच्छतु, कण्टेण्ट् चिन्ता नास्ति, तत् किमपि न परिवर्तयतु, अधः गच्छतु, अधः गच्छतु, स्क्राल् डौन्, अधः इतोपि अधः, इतोपि अधः, इतोपि अधः, न स्क्राल्, भवती भवत्याः मौस् मध्ये वील् अस्ति वा, वील् अस्ति वा, भवत्याः मौस् मूषे वील् अस्ति वा, वील् नास्ति वा,
इनबिल्ट माउस, लैपटॉप माउस इनबिल्ट, टच तर्हि स्क्रीन। यतः गन्तुं भवती न जानाति वा? तर्हि दक्षिणपार्श्वे, दक्षिणपार्श्वे सम्पूर्णतया दक्षिणपार्श्वे नयतु, अधः गच्छतु, वामपार्श्वे गतवती, दक्षिणपार्श्वे गच्छतु, दक्षिणपार्श्वे। तत्र क्लिक् करोतु, तथा अधः आनयतु, गच्छतु। इदानीं क्रियेट् पुल् रिक्वेस्ट् इति कीलकं दृश्यते वा? आम् महोदय। तत्र क्लिक् करोतु। एतावत् कृतं खलु? एवमेव पूर्वं भवत्या दृष्टं कथं कार्यं रक्षणीयम् इति, तत्र कमिट् मेसेज् इति स्थापयित्वा तत्र चिक् चिक् मार्क् आसीत्, तत् क्लिक् कृतवती, तदा भवत्याः कार्यं रक्षितम्। इदानीम् एवम् आगत्य टेलिग्राम् द्वारा यः सङ्केतः मया प्रेषितः तत्र नुदित्वा तत् उद्घाट्य क्रोम् उद्घाट्य कान्ट्रिब्यूट् कृतवती, तदनन्तरम् ओपन् पुल् रिक्वेस्ट् इति आगच्छति चेत् करोति, तथा करोति चेत् भवत्याः परिवर्तनानि, भवत्याः शोधनानि अहं प्राप्स्यामि। अवगतं खलु? एतावदेव, एतावदेव कार्यम्। इदानीं कथं कार्यं करणीयमिति भवती ज्ञातवती, अपि च